अथाष्टमं कांडम् ओम अंधकाय मृत्युवे नमः प्राणापानायते नमन्ताम् इहायमस्तोरोरसासोरासोर्यस्य भागे अमृतस्य लोके उदयेनम् भगो अग्रभिदुदयेनम् सोमोऽहम् सुमान उदयेनम् मरुतो देवा उदिन्दाग्नि स्वस्तये इहते सूर्यः प्राण इहायोरिह देवनाः उत्था निरत्याह्वादेभ्यो दैव्या वाचा भरामसि उत्क्रामातः पुरुषमावपत्थावृत्योः पट्विम् शवमुञ्चमानः माच्चित्थास्माल्लोकादग्ने सूर्यस्य सन्दृशाः तुभ्यम् वातः पवताम् मातरिष्वा तुभ्यम् वर्षम् त्वमृतान्यापाः सूर्यस्ते तन्मे शन्तपादि त्वाम् मृत्युर्दयताम् मा प्रवेष्ठाः उद्यानम् ते पुरुषणावजानम् जीवातुम् ते दक्षतातिम् कृणोमि आहिरो हे मनगम्मम् सुनमृतपथ जर्विर्विदथ मावदासि मा देवनस्तत्र गान्मा चिरो भून्मा जीवेभ्यः प्रमदो मानोगाः पित्रे विश्वे देवाभिरक्षन्तु त्वेह मा गतानामाधीधीधावतम् आरोहतमसो ज्योतिरेह्याते हस्तौरभामहे श्यामश्चत्वामाशबलश्च प्रेषितो यमस्य रक्षीष्वानौ अर्वाण्ये हिमागिरीध्यो मात्र तिष्ठपराङ्मनाः महितम् बन्धामनोगा भीमनेशरे नोर्वम् मेरथतम् ब्रवीरि कमाये तत्तोर्षमा प्रवक्थ भयम् परस्तादभयन्ते अर्वाक् रक्षन्तु त्वाग्नजोने अप्स्वान्ता रक्षतु त्वा मनुष्याय विन्धते वैश्वानरो रक्षतु जातवेदादिव्यस्त्वामात्मा विद्युताः सह मात्वाक्रव्यादभिमंस्तारात् सङ्गसुकाच्च रक्षतु त्वाद्यौ रक्षतु पृथिवीगोर्यश्च त्वा रक्षताम् चन्द्रमाश्च अन्तरिक्षम् रक्षतु देवहेत्याः बोधश्च त्वा प्रतिबोधश्च रक्षताम् स्वप्नश्च त्वारवद्राणश्च रक्षताम् गोपायंश्च त्वा जागृतिश्च रक्षताम् ते त्वा रक्षन्तु ते त्वा गोपायन्तु तेभ्यो नमस्तेभ्यः स्वाहा जीवेभ्यस्त्वा समुदे वायुन्द्रो धाता दधातु सविधायमाणः मा त्वा प्राणो बलम् भासेदसुन्तेन प्रयामसि मा त्वा जम्भस्तम्भ दुर्मातमो विदन्मा जिह्वावरिः प्रभयः कथाः स्याः उत्त्वादित्यावसवो भरन्तो इन्द्राग्ने स्वस्तये उत्त्वाद्यौरत्प्रजापतिरग्रभीत् उत्त्वा मृत्यो रोषधः सोमराज्ञीरमीवरन् अयम् देवायैवास्त्वयम् मामुत्रगादितः इमम् सहस्रवीर्येण मृत्योरुत्पादयामसि उत्त्वा मृत्योरवीवरम् सन्धर्मन्तमयोधराः मा त्वा व्यस्तकेश्यो मा त्वा गरुदो रुदन् आशमवेदम् त्वा पुनः गा पुनः सर्वाङ्गर्वम् ते चक्षुः सर्वमानिश्च ते विदम् व्यवात्ते ज्योतिरबोधपत्तमो अक्रमीत् अवर्तम् मृत्युम् नरदेतिमपलक्ष्मम् निदध्मति आरभस्वे मामृतस्य सृष्टिमच्छिन्द्यमाना जलदष्टिरस्तु ते असुन्दायुः पुनराभराभिरजस्तवोपगामाप्रमेष्ठाः जीवराम् ज्योतिरभ्ये सर्वाङ्गात्वाय अवमुञ्चम् मृत्युपाजानशक्तिम् राघीयायः प्रतरम् ते दधामि
वादात्ते प्राणमादिदं सूर्याच्चक्षुरहं तव यत्ते मनस्तयतद्धारयाविषं वित्त्वाङ्गैर्वदजिह्वजालयपम् प्राणेरत्ताद्विपदाञ्चतुष्पदामग्निमेव जातमभिसन्धमावे नमस्ते मृत्यो चक्षुषे नमः प्राणाशयतेरम् अयम् जीवमावृतेमम् समीरयामसि किणोऽन्यस्मि भेषजम् मृत्यो मा पुरुषम् वधीः जीवलान्नघारिषाम् जीवन्तीमोषधीमहम् त्रायमाणाम् दहमानाम् सहस्वतीहुवे स्मारिष्टदातरे अधिब्रूहि मारभसास्वतेमम् वेदम् सर्वहाजादिहास्तो भवा सर्वो मृतम् शर्म यच्छतमपजिध्यदरितम् भक्तमायोः अस्मे मृत्यो अधिब्रूहीमम् दरस्वोदीतोयमेतो अरिष्टः सर्वाङ्गः सुष्टुञ्जरतः सदायन आत्मन अभुजमस्मृताम् देवानाम् हेतिपरित्वारुणत्वपारया वित्तारजसमुत्वा मृत्योरपीपरम् आरग्निम् क्रव्यारम् निरोहम् जीवात वेते परिहिम् दधामि यत्ते विजानम् रजसम् मृत्योः अनवधश्यम् पदयम् तस्माद्रक्षन्तो ब्रह्मास्मे ब्रह्म कण्मसि कृणोमि ते प्राणापानो जराम् मृत्युम् दीर्घमायुः स्वस्ति वैवस्पतेन प्रहीतान्यपदूताम् चरतोपसेधापि सर्वान् आराधातिम् निर्देतिम् परोग्राह्यम् क्रव्यादः पिशाचान् रक्षो यत् सर्वम् दुर्भूतम् तत्तमयिवापहन्मसि अग्रेष्टे प्राणमृतायश्वरो मन्वे जातवे तथा यथा नरिष्या अमृतः सजोरदस्तर्ते गणोऽपि ततरोते समृध्यता शिवेने साम्यावः पृथिवीयासन्तापे अभिश्रियौ सन्ते सौर्यातपदसंवातो वातु ते हृदे शिवाभिरचरम् त्वापो दिव्याः परस्परीः शिवास्ते सन्तोषधय उत्तारस्या उत्तराम् पृथिवीमपि तत्रत्वा नित्योरक्षराम् सौर्याचन्द्रमसाः बुभा यत्ते वासः परिधानम् याम् देवम् कृणुषे त्वम् शिवन्ते तन्मत्संस्पर्शे द्रोक्षणमन्त्रे यच्छुरेण मञ्जनतासु देशसाहोत्रापवधिकेशश्रो शुभम् मुखम् मानाय प्रमोढीः शिवोदेशाम् व्रीहिजवावलासावदो मधौ एतौ यक्ष्मम् विबाधे एतौ मुञ्चतो अम्भदः यदस्नाधियक्तिवधिधान्यम् कृष्याः पयाः यदाद्या यदनाद्यम् सर्वम् ते अन्नमभिषम् क्रीणोमि अन्ने चत्वारात्रये चोभाभ्याम् परिदद्मति आरेभ्यो जिगत्सुभ्य इमम् मे परिरक्षत शतम् ते युतम् भाजनाम् वे युगे चत्वारि कण्मः इन्द्राग्नी विश्वे देवास्ते नो मन्यम् तामहृणीयमानाः शरदे ताय मन्ताय वसन्ताय ग्रीष्माय परिदद्मधि वर्षाणि तुभ्यम् स्योनानि येषवर्धम् तवोषधीः मृत्युरीशे द्विपदाम् मृत्युरीशे चतुष्पदाम् कस्मात् त्वाम् मृत्योर्कोपदेरुद्भरामि समाबीभेः सोऽरिष्ट नमरिष्यसि नमरिष्यसि माबीभेः न वै तत्र म्रियन्ते नोऽयम् चमन्तमाः सर्वो वै तत्र जीवदेवोरस्वः पुरोषः पशुः यत्रेदम् ब्रह्म क्रियते परिधिर्जीवनायकम् परित्वा पातु समानेभ्यो विचारात् सबन्धुभ्यः अमामिन् भवामृतो जिजीवो माते हासितोरसवशरीरम् ये मृत्यवरेकशतय्यानाष्टादितार्याः मुञ्चन्तु तस्मात्त्वाम् देवा
अग्नेर्वैश्वानरादधे अग्ने शरीरमति पायक्षुरक्षोभासीरवत्नः अतो अमेव चातनः पोतगृणाम भेषजम् रक्षोहणम् वाजिनमालेघम् निमित्तम् वसिष्ठमुपायामि शर्म शिरानो अग्निक्रतुभिस्वनिन्द्रस्वनो दिवासरिषप्पादुरक्तम् अयोदमुष्टो अग्निशायादुधानानुपस्पृशजातवेदस्समिद्धः आजिग्वजामोवरदेवान्वभस्पक्रव्यादो दृष्ट्वापि धत्स्वासम् उभोभयादिन्दुपदेहितम् मुष्टौ हिंसशिशानोपरम् परम् च उदान्तरिक्षे वैराग्यग्नेजम्भैः सम्भेः गभिरादुधानान् अग्ने त्वजम् यातुधानस्य भिन्दिहंसादनिर्हरसाहन्तेनम् प्रपर्वाणि जातवेदश्रेः कव्यात्र विष्णुर्विचेनात्वेनम् यत्रेदानीम् पश्यसि जातवेदस्तिष्ठम् तमग्न उत वाचरम् तम् उतान्तरिक्षेपतम् तम् यातुधानम् तमस्ता विद्य सर्वाशिशानः यज्ञैरिषोः सन्नमानो अग्ने वाचा शल्याजनेहृद्विहारः ताभिर्विद्यहृदये यातुधानाम् प्रतीतो बाहोन् प्रतिबन्धेषाम् उतारब्धाम् स्पृणिहि जातवेद उतारे भाणाम् दृष्टिभिर्जातुधानान् अग्ने गोर्वो निज हि शोचान आमादक्षिङ्कास्तमदन्तेनीः इह प्रब्रूयदमः सोऽग्ने जातुधानो नीलम् कृणोति तमारभस्व समिधारविष्टरचक्षसश्चक्षोषारक्षयैनम् तीक्ष्णेनाग्ने चक्षोषारक्षयज्ञम् प्राञ्चम् वसुभ्यः प्रणायः प्रचेतः हिंसम् रक्षाम् सविषोशोचानम् मात्वा समम् जातुधानादचक्षः विचक्षारक्षः परेपश्य भिक्षुतस्य त्रीणि प्रवेशिणीयग्रा तस्याग्ने वृष्टेरहरसारिणीः त्रेधा मूलम् यातुधानश्च वृष्टा त्रियातुधानप्रसीतिम् तरे त्रितयो अग्ने अनृतेन हन्ति तमर्जिषा स्मोर्जयम् जातवेदः समक्षमेनम् गृढरेणयुन्धि यदग्ने अद्य मेथुना च पातो यद्वाचस्रष्टम् जनयन्तरेभा मन्योर्मनसश्चरव्याः जायते जातयाः विद्यदये जातुधारान् पराश्रणीः तपदा जातुधाराम् पराग्ने रक्षो हरसाश्रणीः पराचिषामोरदेवाश्रणीः पराः सुतृपस्वशोचतश्रणीः पराद्यदेवामे जनम् शृणन्तु तर्यगेनम् शपथायन्तु सृष्टाः वाचास्तेनम् शरवयच्छन्तु मर्मन्विश्वस्येतु प्रसीतीयातुधानाः यः पौरोषेण कविना समन्देयो अश्वेन मधुना यातुधानाः यो अज्ञाया भरति क्षीरमग्ने तेषाम् शीर्षाणि हरसापि वृष्ट्या विषङ्गाम् यातुधानाः भरम् तापावृष्टम् तापजीतरे दुरेवाः परीणाम् देवस्य वितादधातु पराः भागवोषधीनाम् जयन्ताम् संवत्सरीणम् वय उस्त्रियास्तस्य मासीर्यातुधानोरचक्षः पीयोषमग्नेरतमश्चित्सात्तम् प्रत्यन्तमज्जिषाः विद्यमर्मणि सनादग्ने मृणसि यातुधानान्नत्वा रक्षांसेपनाभिज्ञो सहमूरानोदः क्रव्यादो मातेहेत्यामुक्षत नैव्यायाः त्वन्नाग्ने अधरालो दत्तस्त्वम् पश्चादुतरक्षा पुरस्तात् प्रतित्येते अजराः सत्तपिष्टाघजम् संशोषोचतोदहम् तु पश्चात्पुरस्तादधरादुतोत्तरा कवि काव्येण भैवाह्यग्ने सखायमजरोम्ने अग्ने वर्तामर्गस्तन्नाः तदग्ने चक्षः प्रतिधेहि रेभेश भादुजोरेण पश्यति जातुधानान्
अथर्वज्योतिषादैर्ये सत्यम् भूर्वन्तमचितम् न्योढा परित्वाग्नेपुरम् वयम् विप्रम् दहस्य धीमहि दृढद्वर्णम् दिवे दिवे अन्तारम् भङ्गुरावतः विषेण भङ्गुरावतः प्रतिस्म रक्षतो दहि अग्ने दिग्मेन शोचिषा तपोरग्राभिरर्जिभिः विद्योतिराभाग्निराविर्विश्वारिकृते महित्वा प्रादेर्मायाश्च हते दुरे भाष्यः ते शृङ्गे रक्षोभ्यो विनिक्षे एते शृङ्गे अजरे जातवेदस्तिग्महे ते ब्रह्म संसिते पाभ्याम् दुर्गार्दमभिदासम् तम् किमेदिरम् प्रत्यञ्च वर्जिताः जातवेदो विनिक्ष्वा अग्नेरक्षाहम् विशेषति शुक्रतो चीरमर्त्यः श्रुजिष्पावगैद्याः इन्द्रासोमातपतम् रक्ष उब्जतम् निर्पयतम् मृषणातमो वृथाः पराश्रीतमजितोऽन्योषमहमनुदेताम् विशेषमर्त्रिणाः इन्द्रासोमासमगजम् समभ्यागन्तपुरुजयस्तु नवरग्निमाजीरा ब्रह्मद्विषे क्रव्यादे घोरक्षते द्वेषो दत्तमनवायम् श्रीभीतिरे इन्द्रासोमा दुष्कृतो गौरे अन्तरारम्भणे तमाशिप्रविध्यताम् यतो नैषाम् पुनरे कश्चनोदरत्तद्वामस्तु सह सेवन्युवच्छवाः इन्द्रासोमावर्तजकम् दिवो वधम् सम्प्रेथिव्या अघजम् सायतर्हणम् उत्तक्षतम् वर्वतेभ्यो येन रक्षो वावधानम् निजोर्वरथ इन्द्रासोमावर्तजकम् दिवस्पैलग्नितप्तेभिर्जिवमस्मरहम् मुहिः कपुर्वधेभिरजरेभिर्जिणो निवर्षाणे विद्यतम् जन्तो निःस्परम् इन्द्राः सोमापरीवाम् भूत विश्वत इयम् मतिक्षाश्वेव वाजिना याम् माम् होत्रा परिहामि मेधने मा ब्रह्माणि नृपतीर्यजिन्वदम् प्रतिस्मरेताम् सुजगद्भिरेवैर्हतम् दुहोरश्वतो भङ्गुरावरतः इन्द्रासोमानुष्कृते मा सुखम् भोद्यो मा कदाचिदभिदाचदिद्रुः यो वागे न मनसाचरम् तमभिचष्टे अमृते धर्मजोभिः आवयिव काशिला सङ्गृहीतासम् न स्वासत इन्द्रमता एवाकशम् संविहरम् तदेवैर्येवा भद्रम् दोषयम् तिष्पदाभिः अह एवातान् प्रददातु सोम आवादधातु दृढतेरुपस्थे यो नारदम् निप्सति मित्रो अग्ने अश्वादाङ्गवायव्यस्तनूनाम् विपुस्तेनस्ते रजद्दध्वने दृशीयतान्तन्वाच परस्वास्तु तन्वातनाच विश्वः पृथिवीरघो अस्तु विश्वाः प्रदेशश्च दयजो अस्य देवायो मादिवादित्सदिनश्च रक्तम् स्वविज्ञानम् चेयतुषे जनाय सत्यासच्चर्मजनसीपस्पृधाते तयोर्यत्सत्यम् य तदद्रीरस्तमिसोमावधिहम् चादर न वा सोमावृजिनम् हीनो दिनक्षत्रियम् सूर्याधारयन्तम् हनन्दिरक्षोऽहम् च सद्वदन्तमुभाविन्द्रस्य प्रसीतौषयाते यदि वाहमदेतदेवोऽस्मि मोघम् वा देवाप्योहे अग्ने किमस्मभ्यम् जातवेदोहिणीहेद्रोघवाचस्ते निर्वृथम् स चन्दा अद्यामूरीयदि जातु दानो अस्मि यदि वायुस्तदपूरोषस्य अथा स वीरैर्दशभिर्विजोजाजो वा मोघम् जातु धानेत्याह यो माया त्वम् जातु धारेत्याह यो वा रक्षाश्रुचिरस्मीत्याह इन्द्रस्तम् हन्तमहतावधेन विश्वस्य जन्तोरसमस्पदेष्टा प्रयाजिगादिखर्गले वदक्तमवद्रुहस्तम्बाम्बूहमाना
पौरमानम् तमपदापदेशग्रामाणोऽग्रन्तरक्षसोपब्धेः विदिष्टर्थम् मरुतो लिङ्गेक्षतगृभायत रक्षसः सम्पीनश्चन पयोजे भूत्वा पतयम् निरक्तभिर्ये वारिपो दधीरे देवे अध्वरे प्रवर्तय दिवोऽस्मानमिन्द्रहोमधिरम्मघवन् संहीराधि प्राक्तो अपाक्तो अधरातु धक्तो अभिजहि रक्षत पर्वतेन एत उच्चे पादयम् तिष्वराः तव इन्द्रम् विप्सन्ति दिप्सबोधाभ्याम् शिशीते शक्रः पिशूनेभ्यो मधम् नूनम् सृजलशरम् जातुमद्भ्याः इन्द्रो जातो नाम भवत्पराशरोः निर्मधीनाभ्यासताम् अभीतो शक्रः परशो यथा वनम् पात्रेरविन्दन् सदलेति रक्षताः पुलोकयातुम् सुलोकयातुमुतकोकयातम् सुवर्णयातुमुदर्ध्ययातुम् दृढदेवप्रवेण रक्षरिन्द्रा मानो रक्षो अभिनव्यासुनामदपोच्छन्तुमिथदानेकेभिदिनाः पृथिवीरस्वार्थीवात्मात्मम् हरसोऽन्तरिक्षम् दिव्यात्मात्मस्मान् इन्द्रजहिमुवान्तम् यातुधानमुतश्रियम् मायया शासदानाम् विग्रीवासो मूरदेवारुदम् त्वमादेशम् सोऽजमुच्चरन्तम् प्रतीचक्ष्वविचक्ष्वेन्द्रश्च सोमजागृतम् रक्षोऽभ्यो वधवस्य तवशरिम् जातुमद्भ्याः अयम् प्रतिसरो वयर्वीरो वीराजपद्यते वीर्यवान्तमत्नहासोरवीरः परिपाणस्वमङ्गलाः अयम् मणिस्तपत्नः सुवीरस्सहस्वान् वादे सहमाणमुग्रः प्रत्यकृत्यादोषयम् वेति वीरः अनेनेन्द्रो मणिनाः वृत्रमहम् अनेनासूरान् पराभावयम् मनीषे अनेना जयद्या वा पृथिवीभे अनेना जयप्रतिशश्चरः अयम् शाक्यो मणिः प्रतिवर्तप्रतिसरः ओजस्वान् विमृतो वशीयो अस्मान् पातु सर्वदाः तदग्निराः तदुसोमाः बृहस्पतिस्रभितानिन्द्राः ते मे देवाः पुरोहिताः प्रतीतेः कृत्याः प्रतिसरैरजन्तो अन्तर्गेद्या वा पृथिवीताः ऋतलोर्जम् ते मे देवाः पुरोहिताः प्रतीतेः कृत्याः प्रतिसरैरजन्तो ये श्राक्यम् मणिञ्जना वर्माणि कृण्वते शौर्य इव दिव मारस्य विकृत्या बाधते वशे श्राक्येन मणिहर्षीणेव मनीषिणाः अजीषम् सर्वाः प्रतरामिवृथो हन्विरक्षताः या कृत्याङ्गिरहेर्या कृत्याहेर्या कृत्या स्वयम् कृता या वोचान्येभिराभृताः उभयेस्ताः परायन्तु परावतो नवतिम् नाव्याः अस्मै मणिम् वर्म भद्रन्तु देवायन्द्रो विष्णुः सविता रुद्रो अग्निः प्रजापादिः परमेष्ठे विराट् वैश्वानरडश्च सर्वे उत्तमो अस्योषधीरामनड्वान् जगतामिव व्याघ्रस्वपदामिव यमैच्छामामेदामहतम् रतिष्पाशनमन्त्रीताम् स यद्याघ्रोभवत्यसो सिंहासो मृषा असोः सपत्रकर्षदोजोभक्तिमम् मणिम् नैनम् घ्नन्त्यप्सरसोदकम् धर्वानमद्याः सर्वादिशो विराजो विभक्तेमम् मणिम् कश्यपस्तापसजलकश्यपस्ता समीरयत् अभिमस्तेन्द्रो मानुषे बिभ्रत्सम् श्रेषिणेदयत् मणिम् सहस्रवीर्यम् वर्म देवाः कण्वत यस्ताः कृत्याभिर्यस्ताः दीक्षाभिर्यज्ञेन यस्मादिघाहंसति
प्रत्यक्षमिन्द्रदण्डेऽभिवर्येण शतवर्णणा अयमिन्द्रे प्रदेवतरोजस्वान् सञ्जयो मणिः प्रजान्धनम् च रक्षतु परिपाणः सुमङ्गलाः अथपत्रम् अथपत्रम् उत्तराद इन्द्रादपत्रम् नः पश्चाज्योतिषोरपुरस्क्रीः ब्रह्मणे पृथिवीरमहर्वर्म सूर्याः वर्म महिन्द्रश्चाग्निश्च वर्मधारादधातुमे ऐन्द्राग्रम् वर्म बहुलव्यदुग्रम् विश्वे देवानादिविध्यन्ति सर्वे कलमे तन्मन्त्रायताम् सर्वतो बृहदायुष्मान् जनदश्चर्यथाधारे आमाः रुक्षद्देवमणिर्मह्याः रिष्टधारे इमम् मेथिमभिसंवेशद्भङ्गमोपानम् त्रिवरोधमोजाधे अस्मिन्निन्द्रो निदधातु नम्नभिमम् देवासो अभिसंवेशध्वम् दीर्घायुत्वाय शतधारदायायुष्माञ्जलदश्चर्यथासत् सरस्तिधा विशाम् वजरवृत्रः विमृधो वशे इन्द्रो बद्धातु ते मणिञ्जी जीवा अवराजितस्वभयङ्करो वृषा सत्त्वा रक्षतु सर्वतो दिवानक्तम् च विश्वतः यौते मातोन्ममाज्य जातायाः पतिवेदनौ दुर्नामा तत्राय धनिञ्ज उत वत्सवाः पलालानुपलालो सर्गम् कोकम् मलिम् मृतम् परीयागम् आश्रेयम् भव्रिवासवक्षग्रीवम् प्रवीरिणम् वासमृतोमापशृपगुरूमावशृपोऽन्तरा कृणाम्यस्मै भेषजम् वयम् दुर्नामचातरणम् दुर्नामाः च सुनामाः दोभासमृतमिच्छतः आराजानपाहम् सुनामास्त्रैणमिच्छतः यः कृष्णः केशरोरक्तम् रजमृतमुनीयः अरायानस्यामुष्काभ्याम् भंसदोपहन्मसि अनुजिघ्रम् प्रभृशन्तम् कव्यादमुदये रिहम् अरायाम् च कृष्णिनो वजः पिङ्गो अनीरस यस्मास्त्वम् मे निपद्यते भ्राता भूत्वामिदेव च वजस्तान् सहतामितः केवलोपाम् स्थिरेदिनाः यस्वा स्वमन्देम् सरदिनस्तादिक्षदिनाग्रति छायामेव प्रदाम् सौर्यः परिक्रामन्नीरः यः कृणोति मृतवत्सामवतोकामिमाम् स्त्रियम् तमोशे त्वम् नाशयास्याः कमलमञ्जिवम् एषाः परिणत्यन्ति सायम् गर्दभनादिनाः कुसूरादेते दुःखिताः ककुभाः करुमास्त्रिमाः तानोषधेत्तम् गन्धेन विशोचीराम् विनाशया ये कुकुन्धा कुकूरभाकृत्ये दोषानिबिभ्रति क्लीपादेव प्रणत्यन्तो वने कुर्वते घोषम् तानि तो नाशयावधि ये सूर्यन्नतिक्षन्त आतपन्तममुम् दिवः अरायान्वस्तवासिनो दुर्गन्धीन्दोहीरास्यान्मकान्नाशयामति चात्मानवधिमात्रवंश आधाय बिभ्रति स्त्रीणाम् श्रोणिप्रतोदिन इन्द्ररक्षांसि नाशय ये पूर्वे मध्वोऽयन्ति हस्ते शृङ्गाणि बिभ्रतः आवाकेष्टाः प्रहासिनस्तम्बे ये कुर्वते ज्योतिस्तादितो नाशयामसि येषाम् पश्चात्तपदानि पुरः पार्श्वे पुरो कलजाश्च कथो मजावृन्दाय च मट्मटाः कुम्भमुष्कायाशवाः प्राणस्या ब्रह्मणस्पदे प्रतिबोधेन नाशया पर्यस्ताक्षा प्रचङ्कशास्त्रेणाः सन्तु पण्डकाः अवभेषजपादयजमाम् संवृत्सत्यपादिस्वपादिम् स्त्रियम्
उद्धर्षिणम् मरीकेशम् जम्भयन्तम् मरीवृषम् उपयशन्तमुदम् बलम् तुम् तेलकुशारूढम् पदा प्रविद्धे पार्ष्ण्याः स्थालीम् गौरेव स्पन्दना यस्ते गर्भम् प्रतिविषा जातम् वा मारयाते लिङ्गस्तमुग्रहम् वाणवतो हृदजाविधम् ये अम्नो जातान्मारयम् निहोति कानुशेरते स्त्रीभागान् पिङ्गोगम् गर्वान्मासो अभ्रमीवाजतो परिसृष्टम् धारयतु जर्धिनम् आवपादितत् गर्भन्त उग्रौ रक्षताम् भ्रेणयोनिः विभार्यौ पवीरात्तम् गल्वाच्छायकाग्रघात् प्रजायैपत्येत्तापिङ्गः परिपादुलिः व्यासाश्च रक्षात् पञ्चपादादनम् गुरे वृन्दादभिप्रसर्पदः परिपाभिमये मृतात् यामम् माम् समदन्ति पौरोषेयम् चले गर्भान् खादम् निकेशवास्तादितो नासदावसि ये सूर्यात्मनि सर्वम् तिस्नुषे वश्वसूरादधि वयस्ततेषाम् लिङ्गस्य हृदयेधि निविध्यताम् लिङ्गरक्षजायमानम् पापमाम् संस्त्रियम् क्रन् आण्डादो गर्भान्मादभन् बाधश्वेतः किमीदिनाः अप्रजास्त्वम् मात्रवत्समाद्रोदमघमाः वयम् वृक्षादेव स्वयम् कृत्वा प्रियेत्रियमुञ्चतत् याभ्रवोजाश्च शुक्रारोहेणीवृतवृष्णयः अशिक्ये कृष्णावोषधेः सर्वा अर्थावदावसि रायन्तामिमम् पुरुषम् यक्ष्मा देवेऽधि तादधि यासाम् जोष्टिका पृथिवी मादासमुद्रोनम् मेरुधाम् बभूव आपो अग्रम् दिव्यापोषधयः तास्ते यक्ष्मेन स्यालङ्गारङ्गादीनशन् प्रसृणादिस्तम्भेगङ्गा प्रलम्बदेरोदधीरावधामि अंशुमरेः काण्डिनीर्याविशाखाद्वयाः विदेवीरथो वैश्वदेवी रुद्रा पौरुषजीवनेः यद्दः सहस्रमानावीर्याच्च गोबलम् तेनैवमस्माद्यक्ष्मारुषम् मुञ्चदौषधीरथो कृणोमि भेषजम् जीवलान्नकारिषाम् जीवन्तीमोषधीमहम् अरन्धरीमुन्नयन्तीम् पुष्पाम् मधुमधीमिहूवे स्माष्टदादये इगायम् त्वप्रजेनतो मेदिरीर्वच सोमम यथेवम् पारिणामसि पुरुषम् दुरितादधि अग्ने घातो अपाम् गर्भो जारोहम् त्रिपुरम् नवाः ध्रुवाः सहस्राणाम् निर्भेणये सन्ताभृताः अवरोन्वा उदनात्मा नवोषधयः ज्योषम् दुरितम् तीक्ष्णसंज्ञाः मुन्मुञ्चन्तीर्विवरुणा उग्राजावेशदोषणीः अथो बलासनाशरीः कृत्यादोषणीश्चास्तादिहायम् कोषधीः अपर्थीताः सहीयशेर्मेरुसोजाभिष्टौ ताः यन्तामस्मिन् ग्रामे गामश्वम् पुरुषम् पदम् मधोमन्मोलम् मधोमदग्रमाधाम् मधोमन्मध्यम् मेरुधाहम् बभूव मधोमत्पर्णम् मधोमत्पुष्पमासाम् मधो सम्भक्ता अमृतस्य भक्षो घृतमन्नम् दुःखृताम् गोपूरोगमम् यादेष्टियदेष्टे मा पृथिव्या मध्योषधीः तामाः सहस्रपर्यो वृत्योर्मुञ्चन्तम् हृदः वैयाघ्रमणिर्विरुधाम् गायमाणोऽभिषस्तिपाः अमीवाः सर्वः रक्षाम् सपहन्तधि दूरमस्मर सिंहस्येवष्टरथोः संवीजन्ते ज्ञेरेव विजन्ताभृताभ्यः
दवाम्यक्षपुरुषाणाम् मेरद्भिरतिवृत्तो राव्यालेतुश्रोत्याः ममुचानावोषधनोऽग्नेर्वैश्वानगादधि भूमिम् सन्तम् वने कजा साम्राजा वनस्पतिः यारोहन्त्याङ्किरमे पर्वतेषु समेरुजा तानः पयस्पति शिवा ओषधेः सन्तु संहृते याश्चाहम् वेद वेदधोजाश्च पश्यामि चक्षुषा अज्ञातायादेवश्च याजासो विद्मर संहृतम् सर्वाः समग्रा ओषधेर्बोधम् त्वमत सोमम यथेमम् पारयामसि पुरोषम् दुधिकादधि अश्वत्थो दर्भो विरुधाम् सोमो राजामृतम् हरि ब्रीहिर्यवश्च वेषजो दिवस्पुत्रावर्ज्य उज्जीर्धे स्तनयन्द्रभिक्रम् दत्योषधीः यदाः कृष्णिमातरः पर्जन्योरे ददावति तस्यामृतस्येवम् वरम् पुरुषम् पाययामधि अथो कृणोमि भेषजम् यथा सच्छतः जनः वराहो वेदनिर्भरम् न कुलो वेदभेषये सर्वागम् धर्वाया विदुस्तास्मावधेहुवे यदा सुपर्णाङ्गिरधीर्दिव्यायाघरोः विदुः वयाम् त्रिहंसाया विदुर्याश्च सर्वे वदत्रिणाः मृगाया विदुरोडधीस्तास्मावसेहुवे यावदीनामोदधीनाम् कामः प्राश्नन्त्यज्ञायावदीनामयावयाः तावदेस्तुभ्यमोषधेः सर्व यच्छन्त्वाभृताः यावदेनु मनुष्याः भेषजम् भिडयोः विदुः तावदेर्विश्वभेषजीराभरामित्वामभि पुष्पवदे प्रसोवदे फलिनीरपलाबुदा सम्मातरामस्मारिष्टदादरे उत्वाहारणम् पञ्चशलादशादशदा अतो यमस्य वग्निष्वस्माद्येव गिद्भिषात् इन्द्रोः मन्थसुमन्थिताक्रशूरपुरन्दः यथाहनामहेयाः अमित्राणाम् सहस्रशः पूतिरज्जनो पद्मानि पोतिम् सेनाम् कृणोत्पवम् धूमवर्ग्यम् पराद्रश्चामित्राः सत्त्वादधताम् भयम् अमोनश्वत्थनिशेणीकारामोम् खदिराजिनम् ताजग्रङ्गजिमभ्यन्ताम् घन्तेरान्वधकोवधैः परुषाणमोन्वर्णात्मक्रीणोन्वधकोवधैः क्षिप्रम् शरणेव भज्यन्ताम् बृहज्जालेन सन्दीताः अन्तरिक्षम् जालयमासेज्जालदण्डादिशो महीः तेनाभिधायस्योनाम् शक्रस्येनामवापवत् बृहद्धिजालम् बृहदः शक्रस्य वायैः वदः तेन शत्रोनभिधर्वान्यब्जजानमुच्चारेकतमच्चनैषाः बृहत्ते जालम् बृहत इन्द्रजोरसहस्राग्रस्य शतवीर्यस्य तेन शतम् सहस्रमयुतम् जघान शक्रोऽस्योलाभिधानसेनया अयम् लोको जालमासेच्चक्रस्य महतो महान् तेनाहमिन्द्रजालेनामोमस्तमासाभिदधामि सर्वान् सेनिरुग्रार्यन्धिरार्तिश्चानपवाचना शरस्तम् देश्च मोहश्च तैरमो नभिदधामि सर्वान् मृत्यमेवोन्प्रयच्छामि मृत्युपादेन मृत्योर्येण खलादुभास्तेभ्येनान् प्रतिरजामि मध्वा नयदामोन्मृत्यदो रायमदो रामोऽम्भरा परसहस्रान्यन्ताम् जनेन्द्रेणान् मध्यम् भवस्य साध्यायेकम् जालदण्डमस्यत्ययम् चोजसा रुद्रायेकम् वसवयेकमादित्यैरेक उच्यतः विश्वेः देवा उपरिष्टादुभिजन्तोऽयन्तोजसा मध्ये लघ्नन्तोऽयन्तु सेनामङ्गीरसो महे
वनस्पतिवास्वाष्णा गंधर्वात्सरः सर्वान् देवान् पुण्यजनान् पित्रे दृष्टारिष्टारिष्णाभिजधारेणाहोम् इममुक्तावृत्युपाचार्याक्रम्यमुच्यते अमुष्याहन्तुम् कोटम् सहस्रशः धर्मः समिद्धो अग्निरायम् होमः सहस्रः भवच्छमृष्टिबाहुश्च सर्वदेणाहोम् भरतम् प्रत्योराशापद्यन्ताम् क्षुधम् सेदिम् वधम् भयम् इन्द्रश्चाक्षुजालाभ्याम् सर्वदेणाहोम् भरतम् पराजतात्पत्र मित्रानुत्तावत ब्रह्मणा बृहस्पति प्रणुत्तानाम् मामेषाम् मोचकश्च अवपद्यन्तामेषा मानोधानिमासकल्पतिधाविषम् अरेषाम् बहुविभ्यताविषयोभ्यन्तमर्माणि सङ्क्रोशनामेनान्द्या वा पृथिवीरसन्तरिक्षम् सह देवताभिः मा ज्ञातारम् मा प्रतिष्ठाम् वेदन्तमिथो विज्ञानापरन्तमृत्यम् त्रिलक्षतस्रोऽश्वतयो देवरथस्य वरोडाशाश्वपान्तरिक्षमुद्भिः ्यावाक्षतीर्तवोभीषवोन्धर्देशाः किम् करावात्परिरथ्यम् संवत्सरोरथः परिवत्सरोरथोऽवस्थो विराडीशाङ्गीरथमुखम् इन्द्रः संयष्टाश्चन्द्रमास्तारथि इतो जयतो विजय सञ्जयजय स्वाहा जयन्तमरामीजयन्ताम् स्वाहैभ्यो दुराहामीभ्यः नीललोहिते नामो नभ्यवरतमामि।